एकः परमः देवभक्तः आसीत्। सः प्रतिदिनं भक्त्या देवस्य प्रार्थनां करोति स्म, देव कृपया मह्यम् आरोग्यं ददातु, धनं ददातु इति। सः किञ्चिदपि प्रयत्नं न करोति स्म, कार्यं न करोति स्म, देवः साहाय्यं करिष्यति इति तस्य विश्वासः। एकस्मिन् दिने सः वृषभशकटेन गच्छति स्म, मृन्मार्गः आसीत्। तदा वृष्टेः आरम्भः अभवत्। घटिकात्रयं वृष्टिः निरन्तरम् आगतवती। तदा तस्य शकटस्य चक्रं मार्गे अन्तः गतम्। सः उपविश्य, देव कृपया साहाय्यं करोतु, अहं भवतः परमभक्तः अस्मि, कृपया साहाय्यं करोतु इति प्रार्थनां कृतवान्। तदा मार्गे एकः सज्जनः आगतवान्। भक्तं दृष्ट्वा पृष्टवान्, भोः मित्र, किञ्चित् साहाय्यम् आवश्यकं वा इति। तदा भक्तः उक्तवान्, भवतः साहाय्यं न आवश्यकम्, देवः अस्ति, सः एव साहाय्यं करोति इति। तदा सज्जनः गतवान्। किञ्चित् समयानन्तरम् अन्यः एकः आगतवान्। सः अपि तदेव पृष्टवान्, भोः मित्र, किञ्चित् साहाय्यम् आवश्यकं वा इति। तदा भक्तः उक्तवान्, भवतः साहाय्यं न आवश्यकम्, देवः अस्ति, सः एव साहाय्यं करोति इति। सः अपि गतवान्। इदानीं वृष्टिः अधिका अभवत्। जलं तस्य कण्ठपर्यन्तम् आगतम्। तदा पुनः तत्र एकः आगतवान्, पृष्टवान् च, भोः मित्र, किञ्चित् साहाय्यम् आवश्यकं वा इति। तदा भक्तः पुनः उक्तवान्, भवतः साहाय्यं न आवश्यकम्, देवः अस्ति, सः एव साहाय्यं करोति इति। सः अपि गतवान्। वृष्टिः इतोपि अधिका अभवत्। सः जले मृतवान्। तदा सः स्वर्गं गतवान्। सः देवं पृष्टवान्, देव अहं भवतः परमभक्तः, यदा मम कष्टम् अभवत् भवान् किञ्चिदपि साहाय्यं न कृतवान्, भवान् द्रष्टुमपि न आगतवान्, किमर्थम् इति। तदा देवः उक्तवान् यत्, भोः भक्त, अहं त्रिवारम् आगतवान्, पृष्टवान् च, साहाय्यम् आवश्यकं वा इति, परन्तु भवान् न स्वीकृतवान्। यदि भवान् प्रयत्नमेव न करोति चेत् अहं कथं साहाय्यं करोमि। तदा भक्तस्य ज्ञानोदयः अभवत्। यदि वयं प्रयत्नं कुर्मः तर्हि एव देवः साहाय्यं करोति। उद्यमः, साहसं, धैर्यं, बुद्धिः, शक्तिः, पराक्रमः, षडेते यत्र वर्तन्ते तत्र देवः सहायकृत्।